ॐ स्वस्ति न इन्द्रो वृद्धशरवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यम् ऋतं वचमि सत्यं वचमि अवत् ब्रह्मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा न मम शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात् तत् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लेमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् ्रह्मा त्वं विष्णोस्त्वं रुदरास्त्वम् इन्द्रस्त्वम् अग्ने त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वरणादिं तदनन्तरम् अनुस्वारः न्दुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारपूर्वरूपम् अकारोमक्षमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगृहिता सन्धिः सैषा गणेशविद्या गणकऋषिः छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरहस्तम् पाशमं कुशधारिणम् रदं च वरदं हस्तैर्बिभ्राणम् मूषकध्वजम् रक्तम् लम्बोदरं शूर्प कर्णकं रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पै सुपूजितम् भक्तान् कम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतञ्च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदथर्वशीर्षं योधिते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैरण स महापापात् प्रमुच्यते सायमध्यानो दिवसकृतम् पापम् नाशयति प्रातरधिया नो रात्रिकृतम् पापम् नाशयति सायम् प्रातप्रयुञ्जानो अपापो भवति सर्वत्राधियानोपविगणो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षं शिष्याय धेयं यो यदि मोहात्यास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममदिते तं तम तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सवाक्मी भवति चतुर्थ्या मनश्चन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वै श्रवणपो भवति यो लाजैर्यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलवाप्नोति य साज समिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते अष्टौ ब्राह्मणान् साम्यग् सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्याम् प्रतिमा सन्निद्धौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्ववित् भवति स सर्ववित् भवति य एवम् वेद इत्युपनिषत् सहना भवतु सहणो भुणक्तु सह वीर्यं करवावही तेजस्विनावधितमस्तु मा विद्विषावहै शान्ति शान्ति शान्तिः आता गणपती अथर्वशीर्ष पठन कला